महेन्द्र उवाच देवी त्वां स्तोतुमिच्छामि साध्वीनां प्रवरां वरां परात्परां च परमां नहि स्तोतुं क्षमोऽधुना स्तोत्राणां लक्षणं वेदे स्वभावाख्यानतपरं नक्षम प्रकृतिं वक्तुं गुणानां तव सुव्रते शुद्धसत्त्वस्वरूपात्वं कोपहिंसा विवर्जिता न च शब्दो मुनिस्तेन व्यक्तया च त्वयायतः त्वं मया पूजिता साध्वी जननी च यथादितिः दयारूपा च भगिनी क्षमारूपा यथा प्रसू त्वया मे रक्षिता प्राणा पुत्रदारा सुरेश्वरी अहं करोमि त्वां पूज्यां मम प्रीतिश्च वर्धते नित्यं यद्यपि पूज्या त्वं भवेत्र जगदम्बिके तथापि तव पूजां वै वर्धयामि पुनः पुनः ये त्वामाषाढसङ्क्रान्त्या पूजयिष्यन्ति भक्तितः पञ्चम्यां मनसाख्याया मासान्तेवा दिने दिने पुत्रपौत्रादयस्तेषां वर्धन्ते च धनानि च यशस्विनः कीर्तिमन्तो विद्यावन्तो गुणान्विता ये त्वां न पूजयिष्यन्ति निन्दन्त्यज्ञानतो जनाः लक्ष्मीहीना भविष्यन्ति तेषां नागभयं सदा स्तोत्रम् त्वं स्वर्गलक्ष्मी स्वर्गे च वैकुण्ठे कमलाकला नारायणांशो भगवान् जरत्कारुर्मुनीश्वरः तपसा तेजसा त्वां च मनसा सस्रजे पिता अस्माकं रक्षणायैव तेन त्वं मनसाभिधा मनसा देवितुं शक्ता चात्मना सिद्धयोगिनी तेन त्वं मनसा देवी पूजिता वंदिता भवे यां भक्त्या मनसा देवा पूज्यन्त्यनिशं भृशं तेन त्वां मनसा देवी प्रवदन्ति पुराविदः सत्त्वरूपा च देवी त्वं शश्वत्सत्त्वनिषेवया यो हि यद्भावये नित्यं शतं प्राप्नोति तत्समं फलश्रुति इन्द्रश्च मनसां स्तुत्वा गृहीत्वा भगिनीं च तां निर्जगामस्वभवनं भूषावासपरिच्छदाम् पुत्रेण सार्धं सा देवी चिरं तस्थौ पितुर्गृहे भ्रातृभिः पूजिता शश्वन् मान्या वन्द्या च सर्वतः गोलोकात् सुरभिः ब्रह्मं स्तत्रागत्य सुपूजिताम् इदं स्तोत्रं पुण्यबीजं तां सम्पूज्य च पठे तस्य नागभयं नास्ति
तस्य वंशे भवेच्चयः विषं भवेत् सुधातुल्यं सिद्धस्तोत्रं यदा पठेत् पञ्चलक्षजपेन्नैव सिद्धस्तोत्रो भवेन्नरः सर्पशायी भवेत् सोऽपि निश्चितं सर्पवाहनः इति श्री ब्रह्मवैवर्ते महापुराणे द्वितीये प्रकृतिखण्डे मनसोपाख्याने महेन्द्रकृत श्रीमनसादेवी स्तोत्रं सम्पूर्णम्। महेन्द्र उवाच देवी त्वां स्तोतुमिच्छामि साध्वीनां प्रवरां वरां परात्परां च परमां नहि स्तोतुं क्षमोऽधुना। स्तोत्राणां लक्षणं वेदे स्वभावाख्यानतःपरम् न क्षमप्रकृतिं वक्तं गुणानां तव सुव्रते शुद्धसत्त्वस्वरूपात्वं कोपहिंसा विवर्जिता न च शब्दो मुनिस्तेन व्यक्तया च त्वया यतः त्वं मया पूजिता साध्वी जननी च यथादितिः दयारूपा च भगिनी क्षमारूपा यथा प्रसू त्वया मे रक्षिता प्राणा पुत्रदारा सुरेश्वरी अहं करोमि त्वां पूज्यां मम प्रीतिश्च वर्धते नित्यं यद्यपि पूज्या त्वं भवेत्र जगदम्बिके तथापि तव पूजां वै वर्धयामि पुनः पुनः। ये त्वामाषाढसङ्क्रान्त्या पूजयिष्यन्ति भक्तितः पञ्चम्यां मनसाख्यायां मासान्ते वा दिने दिने पुत्रपौत्रादयस्तेषां वर्धन्ते च धनानि च यशस्विनः कीर्तिमन्तो विद्यावन्तो गुणान्विता। ये त्वां न पूजयिष्यन्ति निन्दन्त्यज्ञानतो जनाः लक्ष्मीहीना भविष्यन्ति तेषां नागभयं सदा। स्तोत्रम् त्वं स्वर्गलक्ष्मी स्वर्गे च वैकुण्ठे कमलाकला नारायणांशो भगवान् जरत्कारुर्मुनीश्वरः तपसा तेजसा त्वां च मनसा सस्रजे पिता अस्माकं रक्षणायैव तेन त्वं मनसाभिधा मनसा देवितुं शक्ता चात्मना सिद्धयोगिनी तेन त्वं मनसा देवी पूजिता वंदिता भवे। यां भक्त्या मानसा देवा पूज्यन्त्यनिशं भृशं तेन त्वां मनसा देवी प्रवदन्ति पुराविदः। सत्त्वरूपा च देवी त्वं शश्वत्सत्त्वनिषेवया यो हि यद्भावये नित्यं शतं प्राप्नोति तत्समम्। फलश्रुती
इन्द्रश्च मनसां स्तुत्वा गृहीत्वा भगिनीं च तां निर्जगामस्वभवनं भूषावासपरिच्छदाम्। पुत्रेण सार्धं सा देवी चिरं तस्थौ पितुर्गृहे भ्रातृभिः पूजिता शश्वन् मान्या वन्द्या च सर्वतः। गोलोकात् सुरभिः ब्रह्मं स्तत्रागत्य सुपूजिता इदं स्तोत्रं पुण्यबीजं तां संपूज्य चय पठे। तस्य नागभयं नास्ति तस्य वंशे भवेच्चयः विषं भवेत् सुधातुल्यं सिद्धस्तोत्रं यदा पठेत्। पञ्चलक्षज्जपेन्नैव सिद्धस्तोत्रो भवेन्नरः सर्पशायी भवेत् सोऽपि निश्चितं सर्पवाहनः। इति श्री ब्रह्मवैवर्ते महापुराणे द्वितीये प्रकृतिखण्डे मनसोपाख्याने महेन्द्रकृत श्रीमनसा देवी स्तोत्रं सम्पूर्णम्।